योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम शांति शांति शांति। परम श्रद्धेयाः परम पूज्याः अनवरत स्मरणीयाः प्रभासतीर्थस्य अधिष्ठातारः प्रथम ज्योतिर्लिंगाः भगवन्तः श्री सोमनाथचरणाः भगवन्तः पुराण पुरुषोत्तमाः रसराजप्रभवः अस्माकं सद्गुरवः पूज्याः गुरवः। अत्र समुपस्थिताः सर्वेपि संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः रसिकाः भावुकाः सज्जनाः स्वजनाश्च। भगवतः पुराण पुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन अद्य पुनरेकवारं चैत्रमासे शुक्लपक्षे दशम्यां सोमवासरे एतदनुसारम् एप्रिल मासस्य सप्तमे दिनाङ्के 25 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं वयं स्वजीवनं मङ्गलं कर्तुं मङ्गलाचरणपूर्वकं विवेकचूडामणिरितिग्रन्थस्य वयं मिलित्वा आश्रयं कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः एतस्मिन् दार्शनिकग्रन्थे ध्यानसाधनाप्रकरणे ब्रह्मतत्त्वस्य महत्त्वं प्रतिपादयन्तः सन्ति। अनेन आत्मनः जागरणम् अनेन एतस्य जीवस्य ऊर्ध्वीकरणम् अनेन एतस्य जीवनस्य साफल्यं भविष्यति इति धिया अस्माभिः एतस्य ग्रन्थस्य उपासना क्रियते। भगवत्पादाः ब्रह्मतत्त्वमसि भावयात्मनि इति ध्रुवपङ्क्त्या अस्माकं सर्वेषामपि जीवनम् अन्वयपूर्णं भवेत्। तदर्थम् इमां यात्रां कारयन्ति। प्रातःकाले पुनश्च स्वजीवनस्य किं लक्ष्यं तल्लक्ष्यं प्रति पुनः प्रेरयन्ति। महापुरुषाणाम् इदमेव कार्यं वर्तते यद् जीवस्य जागरणं भवेत्। उपनिषद ग्रन्थानाम् इदं वचनं वर्तते उत्तिष्ठत जाग्रत प्राप्यवरान् निबोधत। तर्हि प्रायः अस्माकं भारतीय परंपरायां ये केचन ग्रन्थाः सन्ति ते सर्वेपि ग्रन्थाः
मानवदेहस्य कल्याणाय एतस्य जीवस्य जागरणाय च वर्तते। एते सर्वेपि ग्रन्थाः तदर्थं सन्ति, जागरणाय वर्तन्ते इमे ग्रन्थाः। अत्र पुनः अस्माभिः यद् विभाति सदनेकधा भ्रमा नाम रूप गुण विक्रियात्मना हेमवत् स्वयं विक्रियं सदा ब्रह्म तत्त्वमसि भावयात्मनि। अत्र सुवर्णस्य उदाहरणेन कः भ्रमः तर्हि नाम रूप गुण गुणात्मकः भ्रमः। भगवतः नाम विहाय अन्येषु नामसु अस्माकं भ्रमणं भवति चेत् सः एकः भ्रमः। रूपेषु अस्माकं भ्रमणं भवति चेत् स एकः भ्रमः। एवं च गुणदोषात्मिका या सृष्टिः वर्तते तत्र विविधानां पदार्थानां ये केचन गुणाः सन्ति तेषु गुणेषु यदि अस्माकं भ्रमणमस्ति चेत् सः एकः भ्रमः। किन्तु अस्माभिः वस्तूनां पदार्थानाम् अवलोकनं क्रियते। अस्माकं परितः यत्किमपि वर्तते तस्य नाम अस्ति, तस्य रूपम् अस्ति, तस्य गुणः अस्ति। किन्तु क्रियारूपेण एतत् सर्वम् अस्माभिः अवलोक्यते। एतत् व्यतिरेकपूर्वकम् अत्र अन्वयः कः तर्हि भगवान् व्यासः अपि एतस्मिन् विषये किमपि कथयति, भगवान् शंकराचार्यः अपि एतस्मिन् विषये एव निगदति। बाह्यजगति जीवनस्य व्यासः भवेत् तद् महत्त्वपूर्णं नास्ति, आभ्यन्तरजगति जीवनस्य व्यासः भवेत्, विस्तारः भवेत् तद् महत्त्वपूर्णं वर्तते। चेतनतत्त्वं ज्ञातुम् अस्माकम् अंतःकरणे अभ्यन्तरजगति या एका चेतना अस्ति तस्याः चेतनायाः विस्तारः कर्तव्यः वर्तते। न तु नाम्नः, न तु रूपस्य, न तु गुणस्य। व्यासः कर्तव्यः, विस्तारः कर्तव्यः चेत् कस्य तर्हि चेतनायाः, सात्विकतायाः विस्तारः कर्तव्यः। नाम्नः पृष्ठे, रूपस्य पृष्ठे, गुणानां पृष्ठे अस्माकं धावनं मास्तु। आभ्यन्तरजगति एव अस्माकं यात्रा भविष्यति चेत् ब्रह्मतत्त्वस्य ज्ञानं भविता। तर्हि एतत् जीवनं तद् ब्रह्मतत्त्वं ज्ञातुमेव वर्तते। ब्रह्मतत्त्वमसि भावयात्मनि। भगवत्पादानाम् इदं वचनं यत् जगति विद्यमानाः ये पदार्थाः सन्ति तेषु पदार्थेषु अस्माकम् एका दृष्टिः भवति। किन्तु दृष्टिः कुत्र भवति? नाम्नी भवति, रूपे भवति, गुणे भवति, क्रियायां भवति, कुत्र भवति? वयं पश्यामः तद् महत्त्वपूर्णं नास्ति, किं पश्यामः तद् महत्त्वपूर्णम् अस्ति। तर्हि मनसः यात्रा बाह्यजगति भवति चेत् प्रायः पदार्थेषु नाम्नां, गुणानां, रूपाणाम् एवावलोकनं क्रियते। कदाचित् सूक्ष्मदृष्ट्या अस्माभिः किमपि अवलोकनं क्रियते चेत् तत्र बुद्धिः कार्यान्विता भवति। भगवत्पादानां शंकराचार्याणाम् इदं वचनमस्ति, प्रायः दार्शनिकग्रन्थानाम् इदं वचनमस्ति। किं वचनमस्ति? तर्हि आत्ममूल्यांकनं कर्तव्यम्, अन्यस्य मूल्यांकनं न कर्तव्यम्। एवं च मूल्यांकनं प्रायः नाम्ना भवति, प्रायः रूपेण भवति,
प्रायः गुणेन भवति। एवंच कस्य का क्रिया वर्तते तां क्रियाम् अवलोक्य अस्माकं मूल्यांकनं भवति। किन्तु स्वमूल्यांकनं सर्वश्रेष्ठं मूल्यांकनम् अस्ति इति कृत्वा भगवत्पादाः कथयन्ति त्वं कः असि इति विचारय, अन्यः कः कः अस्ति तद् न विचारणीयम्। कस्त्वं कोऽहं कुतः आयातः का मे जननी को मे तातः इति स्वमूल्यांकन विषये एव भगवत्पादैः प्रोक्तं वर्तते। कस्य यात्रा कुत्र अस्ति तद्द्रष्टुं तव जीवनं नास्ति, मम यात्रा कुत्र भवति कुत्र गच्छति तद्द्रष्टुम् इमे दार्शनिकग्रन्थाः सन्ति, इमे महानुभावाः सन्ति, महापुरुषाः सन्ति। एवं च अस्माकं जीवनयात्रायाः इदमेव एकं लक्ष्यमस्ति। किन्तु बाह्यजगति बहु कुशलतया अस्माभिः किमपि अवलोकनं क्रियते चेत् भगवत्पादैः उक्तं सः एकः भ्रमः। अहम् अन्यस्य सम्यक् प्रकारेण मूल्यांकनं कर्तुं शक्नोमि, मम तत्र निपुणता अस्ति। कश्चित् जनः कया रीत्या उपविशति, कया रीत्या आगच्छति, कया रीत्या वदति, तेनाधारेण अहं तस्य समग्रस्य जीवनस्य मूल्यांकनं कर्तुं शक्नोमि। एतादृशं प्रावीण्यम् एतादृशं नैपुण्यं मयि वर्तते। एतादृशं यदि कश्चित् वदति भगवत्पादाः कथयन्ति सः एकः भ्रमः। एतत् सर्वं कर्तव्यमस्ति, कया रीत्या उपविशति, कया रीत्या गच्छति, कया रीत्या वदति, एतत् सर्वं मूल्यांकनीयं, किन्तु स्वस्य अन्यस्य न। यावद् अन्यस्य यावद् बहिर्मुखी दृष्टिः तावद् भ्रमः। यदा आभ्यन्तर दृष्टिः तदा ब्रह्म। बाह्य जगति अवलोकनं भ्रमः, आभ्यन्तर जगति अवलोकनं ब्रह्म। एवं प्रकारेण बाह्यकरणानि सन्ति तद्वद् अन्तःकरणमपि वर्तते। तर्हि पंच ज्ञानेन्द्रियाणि सन्ति, तत्र विशेषतः मनः एवं च एका बुद्धि। अस्माभिः विचार्यते यदहं नेत्राभ्यां पश्यामि, अहं कर्णाभ्यां शृणोमि, अहं जिह्वया वच्मि, अहं पद्भ्यां गच्छामि, तथा नास्ति। यदा मनः तत्र संलग्नं भवति ज्ञानेन्द्रियैः सह तदानीमेव ज्ञानेन्द्रियाणि कार्यान्वितानि भवन्ति। यदा बुद्धिः तत्र संलग्ना भवति तदानीमेव भवतु कर्मेन्द्रियाणि सन्ति वा ज्ञानेन्द्रियाणि सन्ति, किन्तु तदानीमेव कार्यान्वितानि भवन्ति। अस्माकं चरणौ न जानीतः यद् मया कुत्र गन्तव्यमस्ति, मनः प्रेरयति वा बुद्धिः प्रेरयति, पश्चात् तत्र पादौ गच्छतः। कर्मेन्द्रियाणि कर्म कुर्वन्ति, किन्तु किं कर्म कर्तव्यम् इति विवेक बुद्धिः तस्य पार्श्वे नास्ति। ज्ञानेन्द्रियाणि ज्ञानम् अर्जयन्ति, किन्तु किं ज्ञानम् अर्जनीयम् इति विवेक बुद्धिः तस्य पार्श्वे नास्ति। मनः कदाचित् प्रेरयति, बुद्धिः कदाचित् प्रेरयति, किन्तु यदा आत्मा प्रेरयति, यदा कश्चित् महापुरुषः प्रेरयति, तस्मिन् समये अस्माकं वास्तविकं किम् अर्जनीयम् अस्माभिः, अस्माकं वास्तविकं लक्ष्यं किं, तत् तदानीं ज्ञातुं शक्यते। एतत् सर्वं मिलित्वा एका विवेकपूर्णा बुद्धिः भवति। तदर्थम् एकं नाम अस्ति ऋतुम्बरा प्रज्ञा। तया प्रज्ञया अस्माभिः इयं यात्रा कर्तव्या वर्तते। या एका सामान्या बुद्धिः वर्तते, या बुद्धिः सर्वेषु जीवेषु सर्वेषु शरीरेषु भवति, पिपीलिकायामपि भवति, गजे अपि भवति। यानि शरीराणि सन्ति तेषु सर्वेषु शरीरेषु इदं वर्तते। कारणं ते सर्वेपि जीवाः जीवन्ति,
किंतु मनुष्यः एकः एव तादृशः यः विवेकबुद्ध्या स्वजीवनलक्ष्यं साधयितुं जीवितुं शक्नोति। नान्यथा मार्कण्डेय पुराणे उक्तं वर्तते ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे। तर्हि अत्र ज्ञानम् इत्यस्य अर्थः भवति व्यावहारिकं ज्ञानं, पदार्थानां ज्ञानं। मम उदरे इदानीं क्षुधा अस्ति, भोजनाय किं कर्तव्यं सर्वेपि जीवाः जानन्ति। इदानीम् अहं क्लान्तः श्रान्तः, निद्रा आवश्यकी अस्ति, सर्वेपि जीवाः जानन्ति। तर्हि ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे। अत्र जन्तुः नाम जीवः। सर्वेपि जीवाः जानन्ति, सर्वेषु जीवेषु ज्ञानं वर्तते, किन्तु आत्मज्ञानं केवलं मनुष्ये अस्ति। तदपि तेन प्राप्तव्यमस्ति। तदर्थं काचित् यात्रा कर्तव्या अस्ति। तदर्थं महानुभावाः सेवनीयाः सन्ति। तदर्थं सद्ग्रन्थाः उपासनीयाः सन्ति इति विवेकबुद्धिः यदा भवति, यदा विवेकबुद्धेः जागरणं भवति, पश्चात् इयं यात्रा भवति, तत्पूर्वं न भवति। अतः वयं पुष्पं पश्यामः, एवं च पुष्पस्य अवलोकनमपि क्रियते सूक्ष्मेक्षिकया। ध्यानपूर्वकं पुष्पं पश्यामः, इदं पुष्पमस्ति, एतस्य पुष्पस्य इदं नाम वर्तते, एतस्य पुष्पस्य एतादृशं रूपम् अस्ति, एतस्य पुष्पस्य इमे गुणाः सन्ति, तत्सर्वं वयं विलोकयामः। अर्थात् भ्रमः। अत्र एकं वाक्यं दृढं कर्तव्यं, यत्र नाम आगच्छति, यत्र रूपम् आगच्छति, यत्र गुणः आगच्छति, तत्र भ्रमः अस्ति इति अस्माभिः इदानीं निर्धारणीयम्। तर्हि पुष्पस्यावलोकनं कर्तव्यं, किन्तु कया दृष्ट्या कर्तव्यं तद् महत्त्वपूर्णं वर्तते। दृष्टेः परिवर्तनं भवति, दृष्टिकोणस्य परिवर्तनं भवति चेत् यात्रा अस्ति वा न तद् ज्ञातुं शक्यते। उदाहरणार्थं कथयामि। महापुरुषाणां कार्यमस्ति दृष्टिदानं। नेत्रदानं परमात्मना कृतं, दृष्टिदानं महापुरुषाः कुर्वन्ति। परमात्मा नेत्रं ददाति वा नेत्रे ददाति, किन्तु ताभ्यां नेत्राभ्यां किम् अवलोकनीयं, दृष्टिः कीदृशी साधनीया। सद्ग्रन्थैः महानुभावैः इदं प्राप्यते। तर्हि श्रीमद्भागवत महापुराणे 11 स्कन्धे दत्तात्रेयस्य 24 गुरूणाम् एकं प्रकरणमस्ति। तस्य प्रकरणस्य मूलं तात्पर्यं किम्? तर्हि तस्य समग्रस्य प्रकरणस्य मूलं तात्पर्यमस्ति, यदि भवतां पार्श्वे दृष्टिः अस्ति चेत् यस्मात् कस्मात् स्थानाद् अपि ज्ञानम् अर्जितुं शक्यते, ज्ञानं प्राप्तुं शक्यते। पृथ्वी वायुराकाश आपोग्निश्चन्द्रमा रवि कपोतो जगरस्सिन्धु पतंगो मधुकृत गजा मधुआ हरिणो मीन पिंगला कुररोर्भका कुमारी शरकृत सर्पः ऊर्णनाभिस्तुपेशकृत्। एवं प्रकारेण तत्र ये केचन गुरवः निर्दिष्टाः सन्ति, तस्मात् दत्तात्रेयेण किमपि अधीतं, किमपि ज्ञातं, किमपि प्राप्तं, तर्हि तस्य समग्रस्य प्रकरणस्य इदमेव तात्पर्यं वर्तते। यदि भवतां पार्श्वे दृष्टिः अस्ति चेत् सर्वत्र गुरुतत्वम् अस्ति। समग्रस्य प्रकरणस्य अयं सारः। यदि दृष्टिः अस्ति, यदि द्रष्टव्यमस्ति चेत् सर्वत्र ईश्वरस्य उपस्थितिः अस्ति, किन्तु यदि द्रष्टव्यमस्ति चेत् नान्यथा अस्माकं नेत्रयोः पुरस्तात् सर्वं भवति, तथापि अस्माभिः द्रष्टुं न शक्यते, कारणं विवेकदृष्टिः नास्ति। तर्हि सद्ग्रन्थानाम् उपासना अस्माभिः अतः कर्तव्या येन विवेकदृष्टेः जागरणं भवेत्। तर्हि पुष्पं विलोक्य अस्माभिः तस्य
रूपस्य गुणगानं क्रियते, तस्य नाम्नः गुणगानं क्रियते, तस्य अद्भुतं स्वरूपं, तस्य अद्भुतः वर्णः, तत्र भ्रमराः आगच्छन्ति। न तज्जलं यन्न सुचारु पंकजं, न पंकजं यद् यदलीन षट्पदम्। एवं प्रकारेण अस्माभिः तस्य समग्रस्य दृश्यस्य अवलोकनं कृत्वा किं नाम, किं रूपं, कः गुणः, का विशिष्टता, किं वैशिष्ट्यम्, एतत् सर्वम् अद्भुततया अवलोक्यते। किन्तु वास्तविक रूपेण तत्र किं द्रष्टव्यं? तर्हि पुष्पं दृष्ट्वा, फलं दृष्ट्वा, दृष्ट्वा स्त्रीणां च यौवनं, त्रीणि रत्नानि दृष्ट्वैव कस्य नो चलते मनः इति एकं पद्यं वर्तते। रामायण संदर्भे भगवान् श्रीरामः लक्ष्मणम् उद्दिश्य इदं पद्यं वदति। तर्हि पुष्पे अपि तादृशं सामर्थ्यं वर्तते, तस्य पुष्पस्य सौन्दर्यं परमात्मना तथा निर्मितं, तत् सौन्दर्यं दृष्ट्वा अस्माकं मनः आकृष्टं भवति। फलम् अपि पूर्णं परिपक्वम् अस्ति चेत् फलं दृष्ट्वा अपि अस्माकं मनः आकृष्टं भवति। किन्तु पुष्पे रसः अस्ति, पुष्पे रूपमस्ति, पुष्पस्य किमपि नाम अस्ति। सर्वेषु पुष्पेषु केचन गुणाः सन्ति, किन्तु एतद् रूपम्, इदं नाम, अयं गुणः, एतत् सौन्दर्यं केनचित् परमात्मना पुष्पे स्थापितं वर्तते, तद् अस्माभिः स्मर्तव्यं वर्तते। यत् इदं पुष्पम् अत्यद्भुतम् अस्ति, तर्हि एतस्य पुष्पस्य निर्माता, रचयिता कीदृशः स्यात्? एतस्मिन् पुष्पे रसः अस्ति, किन्तु सः रासेश्वरः कीदृशः? एतस्मिन् पुष्पे रसः अस्ति, किन्तु उपनिषत्सु यदुक्तं रसो वै सः, सः रसः कीदृशः? तद् अनुसन्धानं कर्तव्यम् अस्ति। तदर्थम् इयं यात्रा वर्तते। स एकः दृष्टिकोणः अस्ति, सा एका दृष्टिः अस्ति, तदस्माभिः विचारणीयं वर्तते। तद् विचारयामः तर्हि शोभनं, न विचारयामः चेत् बाह्यजगति एव अस्माकं दृष्टिः अस्ति, आभ्यन्तरजगति मूलतत्त्वे अस्माकं दृष्टिः नास्ति इति तस्य एकं तात्पर्यं भवति। पुनरेकवारं कथयामि। अस्माभिस्तु एतावत्पर्यन्तं कदाचित् उद्यानं गत्वा कस्यचित् एकस्य पुष्पस्य तत्रैव शाखायां, मनुष्यस्य प्रायः स्वभावः कीदृशः वर्तते? शाखायाम् उत्तमं पुष्पम् अवलोक्यते चेत् मनुष्यः साक्षात् तथैव विचारयति, एतत् पुष्पम् अहं साक्षात् स्वीकरोमि, पुनश्च तथा न विचारयति यदहं भगवतः पूजां करोमि अनेन पुष्पेण। स विचारयति इदं पुष्पं मह्यं रोचते इति कृत्वा अहं सुरभिं ग्रहीतुं मम पार्श्वे एव स्थापयामि। किन्तु प्रकृतिः कथयति, शास्त्राणि कथयन्ति, पुष्पस्य त्रोटनं कृत्वा या शोभा अस्माभिः प्राप्यते, कदाचित् मस्तके पुष्पं संस्थाप्य या शोभा सम्प्राप्यते, ततोप्यधिका शोभा तत् पुष्पं तत्र शाखायामेव विराजते। अत्र अहं तद् एकं कथयितुम् इच्छामि यत् वास्तविकं पुष्पम् उद्यानं गत्वा यानि पुष्पाणि सन्ति, नीतिशतके एकः श्लोकः अस्ति, कुसुमस्तवकस्यैव द्वैवृत्तिर्मनस्विनः मूर्ध्नि वा सर्वलोकस्य शीर्यते वन एव वा। एतस्य श्लोकस्य इदं तात्पर्यं वर्तते, पुष्पस्य द्विविधा गति। एका गतिः वर्तते मूर्ध्नि वा सर्वलोकस्य, मनुष्यस्य मस्तके वा परमात्मना मस्तके वा परमात्मना कंठे मालारूपेण शोभारूपेण तत् पुष्पं तत्र विराजते। यदि पुष्पस्य तत्कार्यं न भवति चेत् तत् पुष्पं तत्रैव विशीर्यते, शीर्यते वन एव वा, तत्रैव सः तत् पुष्पं तत्रैव विकीर्णं भवति, जीर्णं शीर्णं च भवति। तत् पुष्पं जानाति
यत् प्रातःकाले सूर्योदयानन्तरं मम विकासः भवति, सायङ्काले पुनः मम अवसानमस्ति, मम मृत्युः अस्ति, किन्तु आदिनं सम्पूर्णोऽपि दिवसः तेन पूर्णप्रसन्नतायां यापितः भवति। मनुष्यः पुष्पात् एतद् न पठति, नान्यथा सः अपि जानाति ज्ञानं तु अस्ति एव तस्य पार्श्वे, ज्ञानं तु अस्ति एव, किन्तु अनेन ज्ञानेन तेन किं प्राप्तव्यम्? इदमेव प्राप्तव्यं यद् मम जन्म जातं मृत्युः भविष्यति, किन्तु प्रसन्नतापूर्वकं मया इदं जीवनं यापनीयम् अस्ति। यथा उद्याने विविधानि पुष्पाणि सन्ति तद्वत् इदं जगत् अपि परमात्मनः एकम् उद्यानं वर्तते। एतस्मिन् उद्याने अहं साक्षात् अत्र परमात्मनः पुष्परूपेणैव अस्मि। इदं मम एकं सौभाग्यं वर्तते। तया भावनया यदि सः मनुष्यः जीवति, तया भावनया यदि सः मनुष्यः विचारयति चेत् पुष्पात् अपि प्राप्तः एकः दृष्टिकोणः वर्तते। तर्हि पुष्पे यः रसः अस्ति तस्य रसस्य रसास्वादनं तु भ्रमरः एव करोति। पंडितराजः जगन्नाथः एकं पद्यं लिखति भामिनी विलासे। कमलिनी मलिनी करोसि चेतः किमिति बकै रवहेलिता नभिगनै परिणतमकरन्द मार्मिकास्ते जगति भवन्तु चिरायुषो मिलिन्दः। इदमेकं पद्यं वर्तते। कमलिनी मलिनी करोसि चेतः। सरोवरे एकं कमलम् अस्ति, तस्य कमलस्य मुखं म्लानम् अस्ति। केनचित् कविना पृष्टं, कवयः तु प्रकृत्या सह वार्तालापं कर्तुं प्रभवन्ति, शक्नुवन्ति। अतः कविः पृच्छति, कश्चित् सरदयः पृच्छति, हे पुष्प किं जातम्? तस्मिन् समये तत् कमलं वदति, मम मुखं म्लानं वर्तते, कारणं यस्मिन् सरोवरे अहं निवसामि एतस्मिन् सरोवरे केचन बकाः अपि सन्ति, किन्तु ते बकाः मम अवहेलनं कुर्वन्ति। मया सह मम यद् महत्त्वम् अस्ति तद् महत्त्वं ते न जानन्ति। बकैः अवहेलिता अनभिघ्नैः ते बकाः अनभिघ्नाः सन्ति। कमलम् अर्थात् किम्, तस्य सौन्दर्यम् अर्थात् किम्, एतस्य कमलस्य के गुणाः, एतस्मिन् विषये बकाः किमपि न जानन्ति। तथापि इदं कमलं बकानां व्यवहारं दृष्ट्वा तस्य चित्तं म्लानं भवति, तत् पुष्पं पीडितं भवति। पश्चात् कविः कथयति, हे कमल, बकाः किं कुर्वन्ति? ते अनभिघ्नाः बकाः सन्ति। पुष्पेण सह कीदृशः व्यवहारः कर्तव्यः इति ते न जानन्ति। तेषाम् अवहेलनं विलोक्य त्वया चित्तं म्लानं क्रियते, तव चेतसि दुःखं भवति। त्वया तु तत्र दृष्टिः कर्तव्या यत्र भ्रमराः सन्ति। सर्वेपि भ्रमराः प्रातःकाले प्रतीक्षमाणाः भवन्ति, प्रतीक्षां कुर्वन्ति, कदा सूर्योदयः भविष्यति, कदा कमलं विकसितं भविष्यति, कदा अहं तत्र उपविश्य रसपानं करिष्यामि। एतादृशः विचारः त्वया कर्तव्यः। हे कमल, तस्मिन् विषये विचारं कुरु, कारणं भ्रमराः तव रसास्वादं जानन्ति, भ्रमराः जानन्ति यत् कमलस्य किं महत्त्वं, बकाः न जानन्ति। अतः बकेषु दृष्टिः मास्तु, भ्रमरेषु तव दृष्टिः भवतु। अनेन पद्येन अस्माभिः किं ज्ञेयम्? अस्माकं जीवने अपि केचन बकाः अपि भवन्ति, केचन भ्रमराः अपि भवन्ति, किन्तु अस्माकं दृष्टिः कुत्र वर्तते तदस्माभिः ज्ञेयं वर्तते। ये अवहेलनं कुर्वन्ति, अस्माकं माहात्म्यं न जानन्ति, वयं कीदृशाः इति ते न जानन्ति, तादृशैः बकसदृशैः जनैः
मानं सम्माननं च प्राप्तुम् अस्माकं वृत्तिः भवति, किन्तु ये अस्माकं महत्त्वं जानन्ति, तादृशाः भ्रमरसदृशाः रसास्वादकुशलाः ये सन्ति, तत्र अस्माकं दृष्टिः नास्ति चेत् किं, चेतसि पीडा एव भविष्यति। शास्त्राणाम् इदम् एकं मुख्यं प्रयोजनं वर्तते, महापुरुषाणाम् इदम् एकं मुख्यं प्रयोजनं वर्तते, यत् दृष्टिकोणपरिवर्तनं भवेत्। यदि दृष्टिकोणपरिवर्तनं भवति, यदि दृष्टिपरिवर्तनं भवति चेत् साक्षात् सृष्टौ अपि परिवर्तनं ज्ञातुम् अवलोकयितुं शक्यते। तर्हि अत्र भगवत्पादैः अपि उक्तं यत् परमात्मना कीदृशं वातावरणं निर्मितं येन कारणेन इदं पुष्पं विकसितं वर्तते। परमात्मना ब्रह्मणः इदं कार्यं वर्तते। उद्याने विविधाः वृक्षाः सन्ति, उद्याने वनस्पतयः सन्ति, वृक्षाः सन्ति, किन्तु सर्वेषु एवं च सर्वासु शाखासु विभिन्नानि पुष्पाणि विकसितानि भवन्ति। कदा? परमात्मना यदा जलं निर्मितं, परमात्मना यदा सूर्यः निर्मितः, परमात्मना यदा वातावरणं निर्मितं, परमात्मना यदा पृथ्वी निर्मिता, इदं जगत् निर्मितं, पश्चात् एकः तादृशः समयः आगतः, इदानीं चलति सः समयः कः? वसंत ऋतुः। वसंत ऋतुः सर्वाण्यपि पुष्पाणि इदानीं विकसितानि भवन्ति। एकमेव पुष्पं तादृशं वर्तते यत् पुष्पम् इदानीं वसंत ऋतौ विकसितं न भवति, किन्तु तत्र वसंत ऋतोः दोषः नास्ति। पत्रं नैव यदा करीर विटपे दोषो वसन्तस्य किं, नोलूकोऽप्यवलोकते यदि दिवा सूर्यस्य किं दूषणं, धारा नैव पतन्ति चातकमुखे मेघस्य किं दूषणं, यत्पूर्वं विधिना ललाट लिखितं तन्मार्जितुं कक्षमः। नीतिशतके राजर्षि भर्तृहरिः कथयति। तर्हि वसंत ऋतौ सर्वाण्यपि पुष्पाणि विकसितानि भवन्ति चेत् अस्माकं दृष्टिः तत्र भवतु, किन्तु पत्रं नैव यदा करीर विटपे, एकं पुष्पमस्ति, एकः वृक्षः अस्ति, विटपवृक्षः, तस्य विकासः वसंत ऋतौ न भवति, तर्हि तत्र दोषो वसन्तस्य किं? तत्र वसंत ऋतोः कः दोषः? तर्हि दृष्टिदानं कुर्वन्ति सद्ग्रन्थाः, दृष्टिदानं कुर्वन्ति। तर्हि इदं वातावरणं परमात्मना यत् निर्मितं तेनाधारेण अस्माभिः विचार्यते पुष्पं विकसितमस्ति, एतस्य पुष्पस्य नाम अपि अद्भुतं वर्तते, एतस्य पुष्पस्य रूपमपि, एतस्य पुष्पस्य गुणः अपि, एतत् सर्वं महत्त्वपूर्णमस्ति, किन्तु कदा? यदा परमात्मना, यदा ब्रह्मणा तादृशं वातावरणं निर्मितं, तत् सर्वं योजितं, तत्र क्रमेण तत्र योजना कृता। परमात्मनः गणितं कीदृशं वर्तते तत् सर्वं तत्र योजयति, तेनाधारेण तत् पुष्पं विकसितं भवति, एवमेव न भवति। किन्तु विशेषताभिः विशिष्टम् इदं पुष्पम् अस्माभिः जगति अवलोक्यते, किन्तु एतस्य पुष्पस्य विकासः, एतस्य पुष्पस्य सौन्दर्यम्, एतस्य पुष्पस्य जीवनं केनाधारेण वर्तते? तर्हि ब्रह्मणाधारेण वर्तते, परमात्मनः आधारेण वर्तते। तद् अस्माभिः विस्मर्यते। जगति यत्र कुत्रापि अस्माभिः सौन्दर्यं विलोक्यते, तस्य सौन्दर्यस्य पृष्ठे परमात्मा अस्ति। हिंदी भाषायाम् एकं भजनं वर्तते, कदाचित् अवसरः मिलति चेत् तत् श्रोतव्यम्। जिसकी रचना इतनी सुंदर वो कितना सुंदर होगा। एतस्मिन् भजने अपि इदमेव तात्पर्यं तत्र स्थापितम्। अस्माभिः अवलोक्यते यत्किमपि सौन्दर्यम् अवलोक्यते, किन्तु तस्य सौन्दर्यस्य पृष्ठे त्रिभुवन सुंदरः कश्चित् भगवान् तत्र विराजते, तस्य कारणभूता स एव अस्ति इति अस्माभिः प्रतिक्षणं विचारः कर्तव्यः। कारणं ब्रह्मतत्त्वाधारेण, भगवत्तत्त्वाधारेण यदि अस्माकं दृष्टिः अस्ति चेत् सम्पूर्णेऽस्मिन् जगति सौन्दर्यं द्रष्टुं शक्यते।
किन्तु तस्य सौन्दर्यस्य दाता कश्चित् ईश्वरः अस्ति, तस्य सौन्दर्यस्य प्रदाता कश्चित् भगवान् अस्ति। तदर्थम् इयं यात्रा वर्तते। एवं प्रकारेण विविधानां पदार्थानां विविधानि नामानि, विविधाः गुणाः, विविधाः तत्र अनुभवाः, एवं प्रकारेण तत्सर्वं वैविध्यपूर्णं, सम्पूर्णमिदं जगत् वैविध्यपूर्णं, बहुरत्ना वसुन्धरा इति अस्माभिः पठ्यते। ज्ञाने शौर्ये तथा दाने विज्ञाने विनये नये विस्मयो नात्र कर्तव्यः बहुरत्ना वसुन्धरा। पदे पदे च रत्नानि, यत्र यत्र अस्माकं यात्रा भवति तत्र तत्र रत्नानि सन्ति यदि अस्माकं दृष्टिः अस्ति चेत्। योजने रसकूपिका भाग्यहीना न पश्यन्ति बहुरत्ना वसुन्धरा। किन्तु यदि अस्माकं भाग्यं नास्ति, यदि अस्माकं पार्श्वे दृष्टिः नास्ति चेत् पदे पदे च रत्नानि सन्ति, योजने रसकूपिकाः सन्ति, एतत् सर्वमपि भूतले वर्तते, किन्तु दृष्टिः नास्ति चेत् द्रष्टुं न शक्यते। दुर्योधनस्य पार्श्वे दृष्टिः नासीत्, युधिष्ठिरस्य पार्श्वे दृष्टिः आसीत्। अयमेव भेदः। सर्वेषु जनेषु नेत्रे समाने भवतः सर्वेषामपि तत्र कदाचित् आकार विषये कदाचित् स्थूलत्वं, लघुत्वं, गुरुत्वम् इति भवति नेत्रयोः, किन्तु मध्ये यः एकः कृष्णवर्णः भवति नेत्रे तत्तु सर्वेषां समानः भवति, सर्वेपि पश्यन्ति, किन्तु कः किं पश्यति तद् महत्त्वपूर्णम्। अर्थात् दृष्टिः महत्त्वपूर्णा, दृष्टिकोणः महत्त्वपूर्णः इति कृत्वा अत्र भगवत्पादाः पुनः कथयन्ति, मनः एवं च बुद्धिः एव एतस्मिन् विषये विचारयति। एतस्मिन् विषये नाम नामविषये, रूपविषये, गुणविषये, क्रियाविषये। यावत् कालपर्यन्तम् एतेषां विचारः तावत् कालपर्यन्तम् एव एतत् सर्वं भ्रमात्मकम्। एतत् अयमेव भ्रमः, अन्यः कश्चित् भ्रमः नास्ति। तर्हि अनेन पद्येन अस्माभिः तदेव ज्ञेयं वर्तते यद् भगवतः कृपाप्रसादेन यः अस्माभिः दृष्टिकोणः प्राप्तः तेन दृष्टिकोणेन परब्रह्मणः, परतत्त्वस्य, परं ब्रह्मणः इदमेव चिन्तनं कर्तव्यं, तस्यैव भावना कर्तव्या, तस्यैव विचारः कर्तव्यः, न तु अत्र अस्माकं नेत्रयोः पुरस्तात् स्थितानां पदार्थानाम् एव नामगुणरूपविषये विचारः कर्तव्यः। तस्य पृष्ठे किं तत्त्वं कार्यान्वितं वर्तते तत् तत्त्वम् अस्माभिः विचारणीयं। तदर्थम् इयं यात्रा वर्तते इति भगवत्पादानाम् एकं विनम्रं सूचनम् अत्र अनेन प्रकरणेन भवति। अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति। क्षतयस्तु भवन्त्येव जनानां वदतां ध्रुवं, पश्यन्ति ज्ञानिनो दोषान् गुणग्राह्या विपश्चितः। द्वाभ्यां पद्याभ्यां द्वाभ्यां श्लोकाभ्याम् इदं सत्रं भगवच्चरणोः अस्माभिः समर्प्यते। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।